अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। दिल्ली विधानसभा निर्वाचनाय भारतीय जनता पार्टीति दलम् अद्य द्वितीयां सूचीं प्रकाशयेत् इति अनुमीयते। गतदिने कार्यकारी प्रमुखाणाम् उपवेशने प्रत्याशिनां नामविषये चर्चा समाचरितं गता। दिल्ली विधानसभा निर्वाचने समर्थनं प्राप्तुम् अद्य झुग्गी बस्ती प्रधान सम्मेलनं संबोधयेत् गृहमन्त्री अमितशाहः। प्रायः 300 ग्रासादिभिः निर्मितानां गृहाणां प्रतिनिधिभिः समं कुर्यात् असौ मेलनम्। अयोध्यानगरे रामलला इति रामस्य बालस्वरूपस्य प्राणप्रतिष्ठायाः प्रथमवर्षपूर्तिः अद्य। मुख्यमंत्री योगी आदित्यनाथः रामस्य बालस्वरूपस्य कुर्यात् अभिषेकम् अथ महारतीम्। विदेशवार्तायां संयुक्तराज्यामेरिकादेशे राष्ट्रपतिपदाय शपथग्रहणात् प्राक् डोनाल्ड ट्रम्प इत्येषः प्राप्तवान् सन्तोषम्। न्यायालयेन हश्मनीति प्रकरणे अनुबन्धं विनैव असौ विमुक्तः। अन्ते क्रीडावार्तायां मलेशिया ओपन बैडमिंटन इति प्रतियोगितायाः उपान्त्यचक्रीये द्वन्द्वे प्राप्तं चिराग शेट्टी सात्विक साईराज रंकीरेड्डीति युगलम्। उपान्त्यचक्रे दक्षिण कोरिया युगलं सम्मुखीकुर्यात् भारतीयं युगलम्। इदानीं वार्ताः विस्तरेण। दिल्ली विधानसभा निर्वाचनम् आलक्ष्य भारतीय जनता पार्टीति दलस्य द्वितीया सूचिः अद्य प्रकाशयिष्यते इति अनुमीयमानम्। भाजपेति दलस्य केन्द्रीय निर्वाचन समितेः उपवेशने दिल्ली विधानसभा निर्वाचनाय शेष 41 संख्याकानां प्रत्याशिनां नामानि आलक्ष्य विमर्शः अभवत्। उपवेशने अस्मिन् प्रधानमन्त्रिणं नरेन्द्रमोदिनं, गृहमन्त्रिणम् अमितशाहं, रक्षामन्त्रिणं राजनाथसिंहं च समेत्य भाजपेति दलस्य अन्यनेतारः अपि सम्मिलिताः अभवन्। ध्येयमिदं यत् दिल्ली विधानसभायाः 70 संख्याकेभ्यः आसनेभ्यः भाजपेति दलस्य 29 संख्याकानां प्रत्याशिनां प्रथमा सूचिः जनवरी मासस्य 4 दिनाङ्के प्रख्यापिता आसीत्। अस्यां सूच्यां नवदेहलीति आसनात् पूर्वमुख्यमन्त्रिणः अरविन्द केजरीवालस्य समक्षं पूर्वसांसदः प्रवेश वर्मा निर्वाचनसमरे अस्ति। भाजपेति दलस्य पूर्वसांसदः रमेश बिधूड़ी इत्येषः कालकाजी आसनात् मुख्यमन्त्रिपदासीनायाः आतिशी इत्येतस्याः समक्षं निर्वाचनसमरे अस्ति। केन्द्रीय गृहमन्त्री अमितशाहः अद्य नवदिल्ल्यां झुग्गी बस्ती प्रधान सम्मेलन इत्येतत् कार्यक्रमं संबोधयेत्। सम्मेलनं हि एतत् जवाहरलाल नेहरू स्टेडियम इति क्रीडाङ्गणे आयोजितं स्यात्। अत्रान्तरे गृहमन्त्री 300 ग्रासादिभिः निर्मितानां गृहाणां प्रधानैः समं संवादं समाचर्य तेषां समस्यानां समीक्षणं कुर्यात्, अथ तैः समं निजदलस्य योजनाविषये अपि चर्चां कुर्यात्। ध्येयं यत् ग्रासादिभिः निर्मितानां गृहाणां वासिनां मतदातॄणां दिल्ली निर्वाचने महती भूमिका भवति। अयोध्या स्थिते श्रीराम मन्दिरे रामलला इति श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठायाः प्रथमवर्षपूर्तिः अद्य भवेत्। श्रीराम जन्मभूमि तीर्थक्षेत्र न्यासेन एतस्मै वर्षपूर्तिसमारोहाय प्रतिष्ठा 12 इति नाम प्रदत्तम्। अद्यारभ्य जनवरी मासस्य 13 दिनाङ्कं यावत् श्रीराममन्दिरपरिसरे 5 स्थलेषु धार्मिकानुष्ठानानां सांस्कृतिककार्यक्रमाणां च आयोजनं भवेत्। अद्य प्रातःकाले 10 वादनतः महाभिषेकेण सह समारोहस्य समारम्भः भवेत्। तदनन्तरम् अभिजीत मुहूर्ते 12 वादनतः रामलला इति श्रीरामस्य बालस्वरूपस्य महारती भवेत्। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः प्रतिष्ठा 12 इति कार्यक्रमस्य नेतृत्वं कुर्यात्। चन्द्रयान 2 इत्येतस्य प्रक्षेपणम् आलक्ष्य प्रधानमन्त्री नरेन्द्र मोदी स्वसंस्मरणानि श्रावितवान्।
जीरोधा इत्यस्य समवायस्य संस्थापकेन निखिल कामत इत्येतेन सह पीपल बॉय WTF इत्येतस्मिन् पॉडकास्ट इति संवादकार्यक्रमे प्रधानमन्त्री नरेन्द्र मोदी गतदिने स्वविचारान् प्रकटितवान्। तेनोक्तं यत् यदि अस्माकं वैज्ञानिकानां सफलतायां राजनैतिकनेतृत्वं यशः गृह्णाति तर्हि तेषाम् असफलतायाः दायित्वमपि राजनैतिकनेतृत्वेन गृहीतव्यम्। प्रधानमन्त्रिणा उक्तं यत् नियोगस्य असफलतायाः समये वैज्ञानिकानाम् उत्साहवर्धनम् अस्माकं दायित्वं भवेत्। जिस दिन चंद्रयान 2 का लॉन्चिंग होने वाला था, मुझे कई लोगों ने कहा था साहब नहीं जाना चाहिए। मैंने कहा क्यों? बोले साहब ये तो अनसर्टेन होता है, दुनिया में हर देश फेल जाते हैं, 4-4, 6-6 बार करने के बाद होते हैं, आप जाएंगे और कुछ हो गया तो मैंने कहा क्या है, अपयश लेने की मेरी कोई जिम्मेवारी नहीं। क्या मैं गया और हुआ ऐसा कि चंद्रयान लॉन्चिंग में हम लास्ट सेकंड बिखर गए। सारे वहां बैठे हुए लोग परेशान थे, प्रधानमंत्री को कहने की हिम्मत नहीं थी किसी की। लेकिन मैं टेक्नोलॉजी की जितनी समझ तो मैं देख पाता था कि हाँ कुछ गड़बड़ लग रही है, नहीं चल रहा है। आखिरकार एक जो सीनियर मोस्ट थे उन्होंने आके मुझे कहा साहब, मैं कहा चिंता मत कीजिए। सभी को मैं नमस्ते किया। मैं रात को 2 बजे कार्यक्रम था वो, मैं वहां गेस्ट हाउस पर गया, लेकिन मैं सो नहीं पाया। मैंने फिर से करीब आधे पौने घंटे के बाद सबको बुलाया। मैंने कहा देखिए अगर ये लोग थक ना गए हो तो मैं सुबह 7 बजे इनको मिलना चाहता हूँ जाने से पहले, क्योंकि देश को बहुत बड़ा सेटबैक था। लेकिन मैं सेटबैक से रोने धोने करके जिंदगी गुजारने वालों में नहीं था। मैंने कहा मैं सुबह गया और सभी साइंटिस्टों को मैंने कहा अगर कोई फेलियर है तो जिम्मेवारी मेरी है, आपने प्रयास किया, आप निराश मत होइए। और मैंने उनका जितना भी आत्मविश्वास जगा सकता हूं मैंने जगाया और चंद्रयान 3 सफल हुआ। ऐषमः 18 प्रवासी भारतीय दिवस सम्मेलनस्य गतदिने समापनं सञ्जातम्। समापनसत्रं राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सम्बोधितवती। अथ उक्तवती यत् विश्वस्तरे भारतीयमहिलानाम् उपलब्धयः अस्माकं कृते गर्वप्रदाः सन्ति। राष्ट्रपतिवर्या इतोपि कथितवती यत् प्रवासी भारतीयानां सफलता कथाः न केवलं भारताय गौरवावहः सन्ति अपितु जगति लक्षशः जनान् उत्कृष्टप्रयासार्थमपि सम्प्रेरयन्ति। Whether in the fields of technology, medicine, arts or entrepreneurship, the Indian diaspora has made a mark that the world acknowledges and respects. Your success stories are not just a matter of pride for India, but they also inspire millions across the world to strive for excellence. The Pravasi Bharatiya Divas has, over the years, become more than just an event. It is a platform where ideas converge, collaborations are forged, and the bonds between India and its diaspora are strengthened. अत्रान्तरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः विभिन्नेषु क्षेत्रेषु कृतायै उत्कृष्टतायै प्रवासी भारतीय सम्मानमपि प्रदत्तवती। इतः पूर्वं राष्ट्रपतिना ऐषमः 18 प्रवासी भारतीय दिवस सम्मेलने समायोजिता प्रदर्शनी अपि अवलोकिता, यत्र भारतस्य सांस्कृतिकरिक्थं परम्पराः अथ प्रवासी भारतीयानां योगदानं प्रदर्शितम् आसीत्। निर्वाचनायोगः गतदिने दिल्ली विधानसभा निर्वाचनाय अधिसूचना प्रकाशिता। अतः परं प्रत्याशिनः गतदिनात् एव नामाङ्कनं समारब्धवन्तः। नामाङ्कनप्रक्रिया एषा जनवरी मासस्य 17 दिनाङ्कं यावत् प्रचलिष्यति। तत्रैव नामाङ्कनपत्राणाम् अन्वीक्षणं जनवरी मासस्य 18 दिनाङ्के भविष्यति। तावत् प्रत्याशिनः प्रवर्तमानमासस्य 20 दिनाङ्कं यावत् नाम प्रत्यावर्तनं कर्तुं योग्याः भविष्यन्ति। ध्येयं यत् दिल्ली विधानसभा निर्वाचन दिनाङ्कानां घोषणानन्तरम् अत्र निर्वाचनपराः गतिविधयः तीव्रीभूताः। भाजपा कांग्रेस् इति दलद्वयं समेत्य
प्रशासनारूढम् आपदलम् अपि ऐषमः विधानसभा निर्वाचनम् उद्दिश्य प्रत्याशिनां चयने संलग्नानि सन्ति। तावत् नियतेषु स्थलेषु पूर्वमेव घोषितवन्तः प्रत्याशिनः गतदिनात् प्रदेशे प्रचाराभियाने रताः सन्ति। ध्येयं यत् राजधान्यां दिल्ल्यां फेब्रुवरी मासस्य 5 दिनाङ्के एकस्मिन्नेव चरणे निर्वाचनं भविष्यति। मतगणना तावत् फेब्रुवरी मासस्य 8 दिनाङ्के अनुष्ठास्यते। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः प्रयागराजस्य सर्किट हाउस इत्यत्र ऐषमः महाकुम्भाय आकाशवाणी इति विशेषकुम्भवाणी वाहिनी FM 103 इत्येतां लोकार्पितवान्। अत्र कार्यक्रमे केन्द्रीय सूचना प्रसारण राज्यमन्त्री डॉक्टर L मुरुगन इत्येषः अन्तर्जालमाध्यमेन सम्मिलितः जातः। कुम्भवाणीति वाहिन्याः उद्देश्यं सुदूरग्रामेषु निवसद्भ्यः जनेभ्यः, विशेषतः ये हि महाकुम्भे साक्षात् नैव गन्तुं शक्नुवन्ति तेभ्यः महाकुम्भविषयकं परिदृश्य प्रसारणम् अस्ति। देशस्य लोकसेवा प्रसारकस्य प्रसारभारत्याः एषः उपक्रमः न केवलं भारते आस्थायाः ऐतिहासिकीं परम्परां वर्धिष्यते, प्रत्युत श्रद्धालुभ्यः महत्त्वपूर्णाः सूचनाः अपि प्रदास्यति अथ सांस्कृतिक कार्यक्रमाणाम् आनन्दानुभवं गृहे एव स्थित्वा प्रापयिष्यति। संयुक्त राज्य अमेरिका देशे राष्ट्रपतिपदाय शपथग्रहणात् प्राक् डोनाल्ड ट्रम्प इत्येषः प्राप्तवान् सन्तोषदां सूचनां। ध्येयं यत् न्यायालयेन हशमनीति प्रकरणे असौ अनुबन्धं विनैव विमुक्तः घोषितः अस्ति। खेलवार्तायाम् इदानीं मलेशिया ओपन बैडमिंटन इति प्रतियोगितायाः उपान्त्यचक्रीये द्वन्द्वे चिराग शेट्टी सात्विक साईराज रंकीरेड्डी इति युगलं प्राप्तवत्। एतस्मिन् उपान्त्यचक्रीये द्वन्द्वे भारतीयम् एतत् युगलं दक्षिणकोरिया युगलं सम्मुखीकुर्यात्। प्रिय वीक्षकाः, अस्माकं साप्ताहिक संस्कृत कार्यक्रमस्य वार्तावली इत्येतस्य प्रसारणम् अद्य सायं 6:30 भवेत्। अस्यैव च पुनः प्रसारणं श्वः रविवासरे प्रातः 7:30 भविष्यति। अवश्यम् अवलोकयन्तु। विशुद्धेत किं पुनः शुद्ध कर्म कृत। प्रयागे तीर्थराजे संगमे विहरति मनो नित्यम्। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गम्। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।